अस्य यजमानस्य सह कुटुम्बानां क्षेमस्थैर्य विजय अभय आयुः आरोग्य ऐश्वर्याभिवृद्ध्यर्थं समस्त मङ्गलावाप्यर्थं समस्त अभ्युदयार्थं च धर्मार्थ काममोक्षचतुर्विध फलपुरुषार्थसिद्ध्यर्थं विशेषेण यजमानस्य शरीरे समस्तपीडा परिहारार्थम् अस्य यजमानस्य देहारोग्यसिद्ध्यर्थं यजमानस्य जन्मनक्षत्रपूर्वक जन्मनक्षत्रवशात् जन्मराशिवशात् नामनक्षत्रपूर्वक नामराशिवशात् जन्मलग्नवशात् कालचक्रवशात् अङ्गग्रहवशात् नक्षत्रग्रहवशात् बोधग्रहवशात् भूताधिष्ठरिष्ठमहापातक दोषपरिहारार्थम् आयुष्याभिवृद्ध्यर्थं सर्वारिष्ट निवृत्तिद्वारा सर्वारोग्यसिद्ध्यर्थं नक्षत्रपूर्वक आदित्य नवानां ग्रहाणां मध्ये ये ये ग्रहाः अरिष्टस्थानेषु स्थिताः तेषां ग्रहाणाम् आनुकूल्यसिद्ध्यर्थं ये ये ग्रहाः शुभस्थानेषु स्थिताः तेषां ग्रहाणाम् अत्यन्त शुभफल अवाप्यर्थम् अपमुच्युपरिहारद्वारा आयुष्याभिवृद्ध्यर्थं श्रीलक्ष्मीदेवतानुग्रह प्रसादफलसिद्ध्यर्थं श्रीलक्ष्मी देवता हवनाख्यं कर्म करिष्ये। अस्य यजमानस्य सुपर्णसगोत्रोद्भव श्रीनिवासाचार्य पद्मावती नामधेयस्य साई हर्षा नामधेयस्य गुणश्री नामधेयस्य केदार ईश्वर नामधेयस्य अर्धसगोत्रोद्भवस्य श्यामपद्मज नामधेयस्य महिका नामधेयस्य श्रुति नामधेयस्य लक्ष्मणराजशेखर नामधेयस्य कुन्मुन् नामधेयस्य राधिक नामधेयस्य गौतमसगोत्रोद्भवस्य रामकृष्णचन्दुलाल नामधेयस्य राधामणि नामधेयस्य हर्षगोत्रोद्भवस्य शरत् विश्वनाथ नामधेयस्य अमृता विश्वनाथ नामधेयस्य रोहन् नामधेयस्य सुधीर नामधेयस्य श्रीवत्सगोत्रोद्भवस्य महावीरगुर्ति नामधेयस्य अर्चनगुर्ति नामधेयस्य औरु नामधेयस्य अद्य नामधेयस्य मार्कण्डगोत्रोद्भवस्य श्रीनिवासराव नामधेयस्य योगिता नामधेयस्य अनुसिका नामधेयस्य अमूल्य नामधेयस्य नागश्रीदेवी नामधेयस्य मुर्गा नामधेयस्य श्रीमानस्य नागलगोत्रोद्भवस्य लोकतेज नामधेयस्य साई तेजश्री नामधेयस्य लेरा नामधेयस्य भारद्वाजगोत्रोद्भवस्य चन्द्रशेखर शर्मा नामधेयस्य अमरनाथ नामधेयस्य भास्करण वेङ्कट सत्यनारायण नामधेयस्य धनलक्ष्मी नामधेयस्य वेङ्कट पवनकुमार नामधेयस्य वेङ्कट सूर्यकार्तिकेय नामधेयस्य श्रीवत्सगोत्रोद्भवस्य कल्याणरामु नामधेयस्य वेङ्कट नागश्राव्य नामधेयस्य तुषार नामधेयस्य चैत्य नामधेयस्य वाद्रसगोत्रोद्भवस्य सूर्यप्रकाश नामधेयस्य सीतारामानन्दन नामधेयस्य भारद्वाजगोत्रोद्भवस्य वेङ्कट सत्य विश्वनाथ शर्मा नामधेयस्य वेङ्कटरमणी नामधेयस्य नागेश्वर नामधेयस्य वेङ्कट सत्यमीनाकिरण नामधेयस्य कौण्डसगोत्रोद्भवस्य रमेश बाबू नामधेयस्य शैलजा नामधेयस्य मीनाक्षी श्री हासिनी नामधेयस्य शिवगोत्रोद्भवस्य दिलीप कुमार नामधेयस्य जोगुलाम्ब फणि नामधेयस्य वासुवी सङ्कल्प नामधेयस्य विभूति नामधेयस्य सोमनाथ नामधेयस्य सौन्दर्य नामधेयस्य ईश्वरदात्त नामधेयस्य कौण्डसगोत्रोद्भवस्य प्रह्लाद नामधेयस्य श्रीदेवी नामधेयस्य श्रीवत्सगोत्रोद्भवस्य वेङ्कटमणिसम्पत् नामधेयस्य वेङ्कटनागसुधीर नामधेयस्य हारिका नामधेयस्य भारद्वाजगोत्रोद्भवस्य प्रेमचन्द्र नामधेयस्य शकुन्तला नामधेयस्य शेषायी कामेश्वरामथ्या नामधेयस्य सर्वदा नामधेयस्य मौद्गलसगोत्रोद्भवस्य विक्रमकुमार नामधेयस्य मौनिका नामधेयस्य वेदांश नामधेयस्य राघव नामधेयस्य कास्वतगोत्रोद्भवस्य श्रीनिवास सुब्रह्मण्य विश्वनाथ प्रशान्त नामधेयस्य नागवेङ्कट रुक्मिणी गौतमी नामधेयस्य अनघा नामधेयस्य आरोहि नामधेयस्य मणि नामधेयस्य शरणस्य वेङ्कटरमणस्वामी नामधेयस्य काशी अन्नपूर्ण नामधेयस्य मृधु नामधेयस्य पृथु नामधेयस्य यश्वेता लक्ष्मीनारायणप्राणस सुन्दरसगोत्रोद्भवस्य श्रीनिवासराव नामधेयस्य रेणुका नामधेयस्य नागवेङ्कट साई महेश नामधेयस्य आत्रजगोत्रोद्भवस्य सोमराजु स्वरंपूडी नामधेयस्य अश्विनी नामधेयस्य चक्र नामधेयस्य शिवाराध्या नामधेयस्य गोपालकृष्ण हनुमन्तराव नामधेयस्य कनकदुर्गा नामधेयस्य गौतमगोत्रोद्भवस्य सत्यवती नामधेयस्य गौतमगोत्रोद्भवस्य जनार्दनराव नामधेयस्य नागलक्ष्मी नामधेयस्य सान्द्रसगोत्रोद्भवस्य बालसुब्रह्मण्यं नामधेयस्य हरिता नामधेयस्य मारुति शिवगोपाल नामधेयस्य कौणसगोत्रोद्भवस्य शिवप्रसाद नामधेयस्य रामकुमार नामधेयस्य सूर्यनारायण नामधेयस्य अस्य यजमानस्य कल्याणी नामधेयस्य वन्या नामधेयस्य शेषगिरिराव नामधेयस्य अवीप्सा नामधेयस्य आयुष्याभिवृद्ध्यर्थम् अस्य यजमानस्य कुच्छगोत्रोद्भवस्य वेङ्कटगौरी फणिकुमार नामधेयस्य वेङ्कटरमणी नामधेयस्य वेङ्कटश्री नामधेयस्य वेङ्कटगौरी सूर्यनागसाई नरसिंह ओं नामधेयस्य हरिदगोत्रोद्भवस्य गौरीशङ्कर नामधेयस्य वेङ्कटसत्यवती नामधेयस्य वेङ्कटसीतारामचन्द्रराव नामधेयस्य वेङ्कटलक्ष्मीरम्या नामधेयस्य श्रीराम अदितिं नामधेयस्य भारद्वाजगोत्रोद्भवस्य अनिलकुमार जयन्त नामधेयस्य रामलक्ष्मीदेवी नामधेयस्य अनिरुद्ध नामधेयस्य अनिरुद्धीश्वर नामधेयस्य अदिति अस्य यजमानस्य भारद्वाजगोत्रोद्भवस्य पद्मावती नामधेयस्य वेङ्कटसत्यसूर्यशम्भुप्रसाद नामधेयस्य मल्लीश्वर नामधेयस्य शिवगोत्रोद्भवस्य गुरुलु नामधेयस्य आरएसएस कार्यकर्ता नामधेयस्य महावीर विद्यानिकेतन कुटुम्बं नामधेयस्य संस्कृत पाठशाला कुटुम्बं नामधेयस्य भरद्वाजगोत्रोद्भवस्य कल्याण चक्रवर्ती नामधेयस्य नागलक्ष्मी ललितश्रवन्त नामधेयस्य ध्रुवबहुली नामधेयस्य हरितगोत्रोद्भवस्य सीतामचन्दादित्य नामधेयस्य कौणसगोत्रोद्भवस्य द्विकरण नामधेयस्य। कौणसगोत्रोद्भवस्य वीरेश्वरविहारनामधेयस्य साङ्ख्यानसगोत्रोद्भवस्य सीतारामकृष्णनामधेयस्य पण्डिचकलगोत्रोद्भवस्य काशीविश्वनाथनामधेयस्य प्रशान्तनामधेयस्य श्री सन्तोषकार्तिकेयनामधेयस्य भरतगोत्रोद्भवस्य नागभूषणशर्मनामधेयस्य भारतीनामधेयस्य लक्ष्मीरासप्रियनामधेयस्य लक्ष्मीसर्जननामधेयस्य भारतगोत्रोद्भवस्य सूर्यकान्तनामधेयस्य भारतगोत्रोद्भवस्य वेङ्कटेश्वरनामधेयस्य वेङ्कटविजयलक्ष्मीनागपवनिनामधेयस्य वेङ्कटसूर्यनारायण नागसाय अभिनवनामधेयस्य कौणसगोत्रोद्भवस्य वेङ्कटसीतारामशास्त्रीनामधेयस्य सर्घानामधेयस्य काश्यपगोत्रोद्भवस्य वेङ्कटेश्वरनामधेयस्य पद्मजनामधेयस्य मानसनामधेयस्य महतीनामधेयस्य आदर्शनामधेयस्य अभयनामधेयस्य अन्नपूर्णनामधेयस्य भारद्वाजगोत्रोद्भवस्य वेङ्कटशिरीष पवन्कुमारनामधेयस्य नागज्योतिनामधेयस्य वेङ्कटगिरीशनामधेयस्य अनन्तलक्ष्मीनामधेयस्य भारद्वाजगोत्रोद्भवस्य शिवप्रसादनामधेयस्य प्रभाकरनामधेयस्य हिमवतीनामधेयस्य सुरचन्द्रनामधेयस्य श्रावणीनामधेयस्य दियाचन्द्रनामधेयस्य यश्चन्द्रनामधेयस्य सिंहाचलगोत्रोद्भवस्य सन्दीपनामधेयस्य लक्ष्मीशिवचन्द्रनामधेयस्य गगनश्रीनिकेतनामधेयस्य कौणसगोत्रोद्भवस्य एल् अन्नपूर्णनामधेयस्य श्रीवात्मिकानामधेयस्य पराशरगोत्रोद्भवस्य वेङ्कट आशीषनामधेयस्य साईललितानामधेयस्य नागवाग्देवीनामधेयस्य सुभाषिणीदेवीनामधेयस्य कौशिकगोत्रोद्भवस्य रामकृष्णनामधेयस्य कनकदुर्गानामधेयस्य पावनीनामधेयस्य वेङ्कटफणिकपिलेशायुषनामधेयस्य भरद्वाजगोत्रोद्भवस्य क्षत्रिजयराज उपेन्द्रसिंहनामधेयस्य नारायणनामधेयस्य अस्य मानस्य अल्लुत्तरगोत्रोद्भवस्य मनोजकुमारनामधेयस्य अजितानामधेयस्य अल्लुत्तर गुणसाई ऋत्विकनामधेयस्य सरयूनामधेयस्य श्रीवत्सगोत्रोद्भवस्य वेङ्कटशिवल वरलक्ष्मीनामधेयस्य वंशीकृष्णनामधेयस्य सुधापवनीनामधेयस्य अभिनवसुधाकरनामधेयस्य श्रीकाव्यप्रियनामधेयस्य भरद्वाजगोत्रोद्भवस्य कृष्णचैतन्यनामधेयस्य साईकीर्तननामधेयस्य वेणुमाधवशर्मनामधेयस्य जयन्तीनामधेयस्य शरच्चन्द्रनामधेयस्य साईसञ्जयनामधेयस्य हरदश्रीदशगोत्रोद्भवस्य सुब्रह्मण्यम् आदित्यनामधेयस्य वसुन्धरादित्य अत्यं नामधेयस्य अस्य मानस्य परमशिवगोत्रोद्भवस्य मनीष मोहन नायर नामधेयस्य दिव्यमनीष नामधेयस्य आद्य मनीष नायर नामधेयस्य परमशिवगोत्रोद्भवस्य वेङ्कटरत्नो नामधेयस्य कौणसगोत्रोद्भवस्य विश्वनाथ नामधेयस्य मीनाक्षी नामधेयस्य सुवीक्षित नामधेयस्य दाक्षित नामधेयस्य पुष्पवती नामधेयस्य अस्य मानस्य नागुलगोत्रोद्भवस्य दुर्गाराव नामधेयस्य सुनीता नामधेयस्य श्रवणकुमार नामधेयस्य दमयन्ती नामधेयस्य। Om श्रीं ह्रीं श्रीं ॐ महालक्ष्मी। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमः स्वाहा। कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले। कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमः स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमः स्वाहा। महालक्ष्मी नमः स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद। एकं द्वे त्रीणि चत्वारि पञ्च षड् सप्त अष्टौ नव दश एकादश द्वादश। ॐ सप्तते अग्ने समिधः सप्त ऋत्वा सप्त ऋषयः सप्तधाम प्रियाणि सप्त होत्रा सप्त धात्रा सप्तयो वीरापणस्वा स्वाहा। पूर्णाहुतिमुत्तमां जुहोति सर्वं वै पूर्णाहुतिः इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति। सञ्च मे मनश्च मे प्रियञ्च मे कामश्च मे सौमनसश्च मे भद्रञ्च मे श्रेयश्च मे वत्सश्च मे यशश्च मे भगश्च मे द्रविणञ्च मे अन्ताय मे धर्ताय मे क्षेमश्च मे हृदश्च मे विश्वञ्च मे महश्च मे संविच्च मे गात्रञ्च मे सूश्च मे प्रसूश्च मे श्रीरञ्च मे मृतञ्च मे मृतञ्च मे रक्षञ्च मे नामेच्च मे देवातश्च मे दीर्घायुक्तञ्च मे मित्रञ्च मे भयञ्च मे सुगञ्च मे सगनञ्च मे सुस्ताच मे सुदिनञ्च मे स्वाहा।